श्री गणेशाय नमः। कालिका अष्टकम्। विरञ्च्यादिदेवास्त्रयस्ते गुणास्त्री समाराध्य कालीं प्रधाना बभूः। अनादिं सुरादिं मखादिं भवादिं स्वरूपं त्वदीयं न विदन्ति देवाः। जगन्मोहिनीयं तु वाग्वादिनीयं सुहृदपोषणी शत्रुसंहारणीयं वचस्तम्भनीयं किमुच्चाटनीयं स्वरूपं त्वदीयं न विदन्ति देवाः। इयं स्वर्गदात्री पुनः कल्पवल्ली मनोजास्तु कामान् यथार्थ प्रकुर्यात् तथा ते कृतार्था भवन्तीति नित्यं स्वरूपं त्वदीयं न विदन्ति देवाः। सुरापानमत्ता सुभक्तानुरक्ता लसत्पूतचित्ते सदा विर्भवस्ते जपध्यानपूजा सुधाधौतपङ्का स्वरूपं त्वदीयं न विदन्ति देवाः। चिदानन्दकन्दः सन्मन्दमन्द शरच्चन्द्रकोटे प्रभापुञ्जबिम्बम् मुनीनां कवीनां हृदि द्योतयन्तं स्वरूपं त्वदीयं न विदन्ति देवाः। महामेघकाले सुरक्तापि शुभ्रा कदाचिद् विचित्रा कृतिर्योगमाया न बाला न वृद्धा न कामातुरापि स्वरूपं त्वदीयं न विदन्ति देवाः। क्षमा स्वापराधं महागुप्तभावं मया लोकमध्ये प्रकाशीकृतं यत् तव ध्यानपूतेन चापल्यभावात् स्वरूपं त्वदीयं न विदन्ति देवाः। यदि ध्यानयुक्तं पठेद्यो मनुष्यस्तदा सर्वलोके विशालो भवेच्च। गृहे चाष्टसिद्धिर्मृते चापि मुक्ति स्वरूपं त्वदीयं न विदन्ति देवाः। विरञ्च्यादिदेवास्त्रयस्ते गुणास्त्री समाराध्य कालीं प्रधाना बभूः। अनादिं सुरादिं मखादिं भवादिं स्वरूपं त्वदीयं न विदन्ति देवाः। जगन्मोहिनीयं तु वाग्वादिनीयं सुहृदपोषणी शत्रुसंहारणीयं वचस्तम्भनीयं किमुच्चाटनीयं स्वरूपं त्वदीयं न विदन्ति देवाः। इयं स्वर्गदात्री पुनः कल्पवल्ली मनोजास्तु कामान् यथार्थ प्रकुर्यात् तथा ते कृतार्था भवन्तीति नित्यं स्वरूपं त्वदीयं न विदन्ति देवाः। सुरापानमत्ता सुभक्तानुरक्ता लसत्पूतचित्ते सदा विर्भवस्ते जपध्यानपूजा सुधाधौतपङ्का स्वरूपं त्वदीयं न विदन्ति देवाः। चिदानन्दकन्दः सन्मन्दमन्द शरच्चन्द्रकोटे प्रभापुञ्जबिम्बम्
मुनीनां कवीनां हृदि द्योतयन्तं स्वरूपं त्वदीयं न विदन्ति देवाः महामेघकाले सुरक्तापि शुभ्रा कदाचिद् विचित्राकृतिर्योगमाया न बाला न वृद्धा न कामातुरापि स्वरूपं त्वदीयं न विदन्ति देवाः क्षमा स्वापराधं महागुप्तभावम् मया लोकमध्ये प्रकाशीकृतं यत् तव ध्यानपूतेन चापल्यभावात् स्वरूपं त्वदीयं न विदन्ति देवाः यदि ध्यानयुक्तं पठेद्यो मनुष्यस्तदा सर्वलोके विशालो भवेच्च गृहे चाष्टसिद्धिर्मृते चापि मुक्ति स्वरूपं त्वदीयं न विदन्ति देवाः विरञ्च्यादिदेवास्त्रयस्ते गुणास्त्री समाराध्य कालीं प्रधाना बभूः अनादिं सुरादिं मखादिं भवादिं स्वरूपं त्वदीयं न विदन्ति देवाः जगन्मोहिनीयं तु वाग्वादिनीयं सुहृदपोषणी शत्रुसंहारणीयं वचस्तम्भनीयं किमुच्चाटनीयं स्वरूपं त्वदीयं न विदन्ति देवाः इयं स्वर्गदात्री पुनः कल्पवल्ली मनोजास्तु कामान् यथार्थ प्रकुर्यात् तथा ते कृतार्था भवन्तीति नित्यं स्वरूपं त्वदीयं न विदन्ति देवाः सुरापानमत्ता सुभक्तानुरक्ता लसत्पूतचित्ते सदा विर्भवस्ते जपध्यानपूजा सुधाधौतपङ्का स्वरूपं त्वदीयं न विदन्ति देवाः चिदानन्दकन्दहसन्मन्दमन्द शरच्चन्द्रकोटे प्रभापुञ्जबिम्बम् मुनीनां कवीनां हृदि द्योतयन्तं स्वरूपं त्वदीयं न विदन्ति देवाः महामेघकाले सुरक्तापि शुभ्रा कदाचिद् विचित्राकृतिर्योगमाया न बाला न वृद्धा न कामातुरापि स्वरूपं त्वदीयं न विदन्ति देवाः क्षमा स्वापराधं महागुप्तभावम् मया लोकमध्ये प्रकाशीकृतं यत् तव ध्यानपूतेन चापल्यभावात् स्वरूपं त्वदीयं न विदन्ति देवाः यदि ध्यानयुक्तं पठेद्यो मनुष्यस्तदा सर्वलोके विशालो भवेच्च गृहे चाष्टसिद्धिर्मृते चापि मुक्ति स्वरूपं त्वदीयं न विदन्ति देवाः विरञ्च्यादिदेवास्त्रयस्ते गुणास्त्री समाराध्य कालीं प्रधाना बभूः अनादिं सुरादिं मखादिं भवादिं स्वरूपं त्वदीयं न विदन्ति देवाः
जगन्मोहिनीयं तु वाग्वादिनीयं सुहृदपोषणी शत्रुसंहारणीयं वचस्तम्भनीयं किमुच्चाटनीयं स्वरूपं त्वदीयं न विदन्ति देवाः। इयं स्वर्गदात्री पुनः कल्पवल्ली मनोजास्तु कामान् यथार्थ प्रकुर्यात् तथा ते कृतार्था भवन्तीति नित्यं स्वरूपं त्वदीयं न विदन्ति देवाः। सुरापानमत्ता सुभक्तानुरक्ता लसत्पूतचित्ते सदा विर्भवस्ते जपध्यानपूजा सुधाधौतपङ्का स्वरूपं त्वदीयं न विदन्ति देवाः। चिदानन्दकन्द हसन्मन्दमन्द शरच्चन्द्रकोटे प्रभापुञ्जबिम्बम् मुनीनां कवीनां हृदि द्योतयन्तं स्वरूपं त्वदीयं न विदन्ति देवाः। महामेघकाले सुरक्तापि शुभ्रा कदाचित् विचित्रा कृतिर्योगमाया न बाला न वृद्धा न कामातुरापि स्वरूपं त्वदीयं न विदन्ति देवाः। क्षमा स्वापराधं महागुप्तभावं मया लोकमध्ये प्रकाशीकृतं यत् तव ध्यानपूतेन चापल्यभावात् स्वरूपं त्वदीयं न विदन्ति देवाः। यदि ध्यानयुक्तं पठेद्यो मनुष्यस्तदा सर्वलोके विशालो भवेच्च गृहे चाष्टसिद्धिर्मृते चापि मुक्ति स्वरूपं त्वदीयं न विदन्ति देवाः। विरञ्च्यादिदेवास्त्रयस्ते गुणास्त्री समाराध्य कालीं प्रधाना बभूः अनादिं सुरादिं मखादिं भवादिं स्वरूपं त्वदीयं न विदन्ति देवाः। जगन्मोहिनीयं तु वाग्वादिनीयं सुहृदपोषणी शत्रुसंहारणीयं वचस्तम्भनीयं किमुच्चाटनीयं स्वरूपं त्वदीयं न विदन्ति देवाः। इयं स्वर्गदात्री पुनः कल्पवल्ली मनोजास्तु कामान् यथार्थ प्रकुर्यात् तथा ते कृतार्था भवन्तीति नित्यं स्वरूपं त्वदीयं न विदन्ति देवाः। सुरापानमत्ता सुभक्तानुरक्ता लसत्पूतचित्ते सदा विर्भवस्ते जपध्यानपूजा सुधाधौतपङ्का स्वरूपं त्वदीयं न विदन्ति देवाः। चिदानन्दकन्द हसन्मन्दमन्द शरच्चन्द्रकोटे प्रभापुञ्जबिम्बम् मुनीनां कवीनां हृदि द्योतयन्तं स्वरूपं त्वदीयं न विदन्ति देवाः। महामेघकाले सुरक्तापि शुभ्रा कदाचित् विचित्रा कृतिर्योगमाया न बाला न वृद्धा न कामातुरापि
स्वरूपं त्वदीयं न विदन्ति देवाः। क्षमा स्वापराधं महागुप्तभावं मया लोकमध्ये प्रकाशीकृतं यत् तव ध्यानपूतेन चापल्यभावात् स्वरूपं त्वदीयं न विदन्ति देवाः। यदि ध्यानयुक्तं पठेद्यो मनुष्यस्तदा सर्वलोके विशालो भवेच्च। गृहे चाष्टसिद्धिर्मृते चापि मुक्ति स्वरूपं त्वदीयं न विदन्ति देवाः। विरञ्च्यादिदेवास्त्रयस्ते गुणास्त्री समाराध्य कालीं प्रधाना बभूः। अनादिं सुरादिं मखादिं भवादिं स्वरूपं त्वदीयं न विदन्ति देवाः। जगन्मोहिनीयं तु वाग्वादिनीयं सुहृदपोषणी शत्रुसंहारणीयं वचस्तम्भनीयं किमुच्चाटनीयं स्वरूपं त्वदीयं न विदन्ति देवाः। इयं स्वर्गदात्री पुनः कल्पवल्ली मनोजास्तु कामान् यथार्थ प्रकुर्यात् तथा ते कृतार्था भवन्तीति नित्यं स्वरूपं त्वदीयं न विदन्ति देवाः। सुरापानमत्ता सुभक्तानुरक्ता लसत्पूतचित्ते सदा विर्भवस्ते जपध्यानपूजा सुधाधौतपङ्का स्वरूपं त्वदीयं न विदन्ति देवाः। चिदानन्दकन्दहसन्मन्दमन्द शरच्चन्द्रकोटे प्रभापुञ्जबिम्बं मुनीनां कवीनां हृदि द्योतयन्तं स्वरूपं त्वदीयं न विदन्ति देवाः। महामेघकाले सुरक्तापि शुभ्रा कदाचिद् विचित्राकृतिर्योगमाया न बाला न वृद्धा न कामातुरापि स्वरूपं त्वदीयं न विदन्ति देवाः। क्षमा स्वापराधं महागुप्तभावं मया लोकमध्ये प्रकाशीकृतं यत् तव ध्यानपूतेन चापल्यभावात् स्वरूपं त्वदीयं न विदन्ति देवाः। यदि ध्यानयुक्तं पठेद्यो मनुष्यस्तदा सर्वलोके विशालो भवेच्च। गृहे चाष्टसिद्धिर्मृते चापि मुक्ति स्वरूपं त्वदीयं न विदन्ति देवाः। विरञ्च्यादिदेवास्त्रयस्ते गुणास्त्री समाराध्य कालीं प्रधाना बभूः। अनादिं सुरादिं मखादिं भवादिं स्वरूपं त्वदीयं न विदन्ति देवाः। जगन्मोहिनीयं तु वाग्वादिनीयं सुहृदपोषणी शत्रुसंहारणीयं वचस्तम्भनीयं किमुच्चाटनीयं स्वरूपं त्वदीयं न विदन्ति देवाः। इयं स्वर्गदात्री पुनः कल्पवल्ली
मनोजास्तु कामान् यथार्थ प्रकुर्यात् तथा ते कृतार्था भवन्तीति नित्यं स्वरूपं त्वदीयं न विदन्ति देवाः सुरापानमत्ता सुभक्तानुरक्ता लसत्पूतचित्ते सदा विर्भवस्ते जपध्यानपूजा सुधाधौतपङ्का स्वरूपं त्वदीयं न विदन्ति देवाः चिदानन्दकन्दः सन्मन्दमन्द शरच्चन्द्रकोटे प्रभापुञ्जबिम्बम् मुनीनां कवीनां हृदि द्योतयन्तं स्वरूपं त्वदीयं न विदन्ति देवाः महामेघकाले सुरक्तापि शुभ्रा कदाचिद् विचित्रा कृतिर्योगमाया न बाला न वृद्धा न कामातुरापि स्वरूपं त्वदीयं न विदन्ति देवाः क्षमा स्वापराधं महागुप्तभावं मया लोकमध्ये प्रकाशीकृतं यत् तव ध्यानपूतेन चापल्यभावात् स्वरूपं त्वदीयं न विदन्ति देवाः यदि ध्यानयुक्तं पठेद्यो मनुष्यस्तदा सर्वलोके विशालो भवेच्च गृहे चाष्टसिद्धिर्मृते चापि मुक्ति स्वरूपं त्वदीयं न विदन्ति देवाः।